श्री राधा कृष्ण चरण कमलेभ्यो नमः। श्रीमद्भगवत गीता। ओम श्री परमात्मने नमः। अथ करन्यासः। ओमास्य श्रीमद्भगवत गीता माला मंत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप छन्दः। श्रीकृष्णः परमात्मा देवता। अशोचयानन वशोचस्त्वं प्रज्ञावादांस भाषसे इति बीजं। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजित शक्तिः। अहं त्वया सर्वपापेभ्यो मोचयिष्यामि मा शुचयित कीलकम्। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति अंगुष्ठाभ्यां नमः। न चैनं क्लेदयन्ति आपो न शोषयति मारुति इति तर्जनीभ्यां नमः। अच्छेदयोऽयं दाह्योऽयं क्लेद्यो शोषयैव चेति मध्यमाभ्यां नमः। नित्या सर्वगतः स्थाणुरचलोऽयं सनातनैतनामिकाभ्यां नमः। पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशीति कनिष्ठिकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपृष्ठाभ्यां नमः। इति करन्यासः। अथ हृदयादिन्यासः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः। न चैनं क्लेदयन्ति आपो न शोषयति मारुत इति शिरसे स्वाहा। अच्छेदयोऽयं दाह्योऽयं क्लेद्यो शोषयैव च इति शिखायै वसट। नित्या सर्वगतः स्थाणुरचलोऽयं सनातन इति कवचायुः। पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशः इति कनिष्ठिताय बहुशठ। नानाविधानि दिव्यानि नानावर्णाकृतीनि चेत्यस्त्राय फटः। श्रीकृष्ण प्रीत्यर्थे पाठे विनियोगः। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिनः मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिनः मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तुते व्यास विशालबुद्धे फुल्लारविन्दायतपत्रनेत्र। येन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमय प्रदीपः। प्रपन्न पारिजाताय पत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचारूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धार नीलोत्पलः। शल्यग्राहवती कृपेण बहिनी कर्णेन वेलाकुलः। अस्वस्थाम विकर्ण घोरमकरः दुर्योधनावर्तने। सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचा सरोजममलं गीतार्थगन्धोत्कटम्। नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितं। लोकै सज्जनशतपथैरैः प्रीयमानमुदः। भूयात् भारत पंकजं कलिमल प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पंगुं लङ्घयते गिरं। यत्कृपातमहं वन्दे परमानन्दमाधवम्। अथ गीता माहात्म्यं। गीताशास्त्रमिदं पुण्यं या पठेत प्रयतापुमान्। विष्णो पदम पापनोति भयशोकादिवर्जितः।
गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्तहि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सद्गीतां वशिष्णानं संसारमलनाशनं गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मादिविनिश्रितः भारतामृतसर्वस्वं विष्णोर्वक्त्रादिविनिश्चितं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्श्वो वत्सः सुधीर्भोक्तः दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मंत्रस्य तस्य नामानि यानि कर्मप्येकं तस्य देवस्य सेवः अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वंदे विष्णुं भवैहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगः ध्यानावस्थिततदगतेन मनसः पश्यन्त यं योगिनः यशान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ॐ अथ गीता नामानि गीता गंगा च गायत्री सीता सत्या सरस्वती ब्रह्म विद्या ब्रह्मवल्ली त्रिसंध्या मुक्त गेहनी अर्धमात्रा चिदानंदा भवानी भ्रांतनाशिनी वेदत्रयी परानंता तत्वार्थ ज्ञान मंजरी। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवाश्चैव किं कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यतां पाण्डवपुत्राणामाचार्यमहतीं च मुं व्यूढां द्रुपदपुत्रेण तव दिश्येन धीमतः अत्र शूरा महेश्वासा भीमा अर्जुन समायुधे युधानो विराटस्य द्रुपदस्य महारथा दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरजितकुन्तभोजस्य शैव्यस्य नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टा एतानि बोधद्विजोत्तम नायिका मम सैन्यस्य संजार्थं तान् ब्रवीमते भवान् भीष्मस्य कर्णस्य कृपश्च शमतिञ्जयः अश्वस्थामा विकर्णस्य सोमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहरणः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तुद्मे तेषां बलं भीमाभिरक्षितम् ऐनिश्च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन हर्षं कुरु वृद्धः पितामहः सिंहनादं विनदोच्चैः शङ्खं तद्मुखप्रतापवान् तथा शङ्खास्य वैर्यस्य पडवालकगोमुखः सैसैवाभ्यन्यन्तस्य सत्तस्त्वमलोभवत् तथा श्वेतैर्हैर्युक्ते महत् सन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्खौ प्रददमतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय
पौंड्रम दतमौ महाशंखम भीमकर्मावृकोदरा अनंत विजयम राजा कुंती पुत्रो युधिष्ठिरः नकुला सह देवेश्च सुघोष मणिपुष्पकौ काश्यस्य परमेशुवासः शिखण्डी च महारथा दृष्टद्युम्नो विराटस्य सात्विकश्च अपराजिता द्रुपदो द्रौपदेयाश्च सर्वसा पृथिवीपते सौभद्रस्य महाबाहु शंखान् ददमु पृथक् पृथक् सा भूषोधाश्च राष्ट्राणां हृदयान् विदारयत् नवस्य पृथिवीं तुच्चैव तुमुलो विनुनादयन् अथ विवस्तान् तान् दृष्ट्वा तत्राष्टान् कपिध्वजा प्रवर्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमहामहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान् निरीक्षेऽहं योद्धकामानुपस्थितान् कैरम्यासायोधभ्यामस्मिन् रणसमुद्रमे योत्सयमानानवेक्षेयम् एते यत्र समागतः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखता सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् संवेतान् कुरुनीतिः तत्रः पश्यति स्थितान् पार्थ पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पौत्रान् पौत्रान् सखीस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षा कौन्तेय सर्वान् बन्धून् वस्थितान् कृपया पर्याविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेयं स्वजनं कृष्णयूथं समुपस्थितं सीदन्तं मम गात्राणि मुखं च परशुश्वतः वेपतस्य शरीरे मे रोमहर्षस्य जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परदह्यते न च शक्नोमवस्थातुं भ्रमतीव च मे मनः निमत्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा सुजनमाहवे न काञ्चे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काञ्चितं नो न राज्यं भोगा सुखानि च तयमेव स्थिता युद्धे प्राणाः त्यक्त्वा धनानि च आचार्याः पितरः पुत्राश्च तथैव च पितामहः मातुला श्वशुरः पौत्रा श्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि तोऽपि मधुसूदन अपितृलोकराज्यस्य हेतो किं नु मही कृते नियति धातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमिवाश्रये दस्मान् त्वेतानाथकायिनः तस्मान्नारः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिना स्याम माधव यद्यपि ते न पश्यन्ते लोभोपहत चेतसः कुलक्षये कृतं दोषं मित्रद्रोहे च पातकं कथं न जेयमस्माभिपापादस्मिन् निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यभिः जनार्दनः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृत्स्नम् धर्मो भविभवेत्युत अधर्मात् अभिविवात् कृष्ण प्रदुष्यन्ते कुलस्त्रियः स्त्रीषु दुष्टासु वारश्रेय जायते वर्णशङ्करः शङ्करौ नरका एव कुलघनानां कुलस्य च पतन्ति पितरो हि येषां लुप्तपिण्डोदक्रिया दोषैरेतैः कुलघनानां वर्णशङ्करकारकैः उत्साद्यन्ते जाति धर्मा दुर्धर्मास्य शाश्वता उत्सन्नि कुलधर्माणां जनार्दन मनुष्य उत्सन्नि कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति तेन शुश्रुमः अहो बत महत पापं कर्तुं विवसिता वयं यद्राज्यसुखलोभेन हन्तुं सुजनमुद्यता यदि मामप्रतीकारमशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युस्तन्मे चेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थोपाविशत्
विसृज्य सरम चापम शोक संविघ्न मानसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्यायः। हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत। अथ द्वितीयो अध्यायः। ओम श्री परमात्मने नमः। अथ द्वितीयो अध्यायः। संजय उवाच तम तथा कृपयाविष्टमश्रु पूर्णाकुलेक्षणं विषेदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टं स्वर्ग्यमकीर्तिकरमर्जुनः। क्लेब्यं मा इष्मगमः पार्थ नैतत्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः। अर्जुन उवाच कथं भीष्महं शङ्खे द्रोणं च मधुसूदनः इषुभिः प्रतियोत्सयामि पूजारहावरिसूदनः। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तं भज्यमपीह लोके हत्वा च कामास्तु गुरून् नैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विदमः कतरन्नो गरीयो यदवा जयं यदवा नो जेयु यानेव हत्वा न जिजीविषाम तेव स्थिता प्रमुखे धातराष्ट्रः। कार्पण्यदोषोपः स्वभावः प्रच्छां त्वां धर्मसम्मूढचेतः यच्छ्रेयःन्निश्चितं ब्रूहि शिष्यतेऽहं साधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममाप्यनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावशपत्रं हृद्यं राज्यं सुराणामपि चाधिपत्यं। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्सयति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोचयानन वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून् पंडितः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वैमतः परं देहनो यस्मिन् यथा देहे कौमारं यौवनं जरः तथा देहान्तिर्प्राप्तिर्धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदः आगमापायनो नित्यास्तातिथिषु भारतः यम हि न विचिन्ते ते पुरुषं पुरुषरश्व सम दुःख सुखं धीरं स्वमृत्वाय कल्पते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टयोऽन्तस्य त्वनयोस्तत्त्वदर्शिवे अविनाशी तु तद्विद्येन सर्वमिदं ततं विनाशमभ्यस्यायस्य न कश्चित् कर्तुमर्हति अन्तवन्ते मे देहा नित्यसोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् दुष्य भारत येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो न यं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यमेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकं वाशाचिरीडानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेदोऽयं दाह्योऽयं क्लेद्योत्सैव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः अव्यक्तोऽयं चिन्तोऽयं विकारोऽयं मुच्यते तस्माद्देवं विदुत्तैनं नानुशोचति
सोचितुमर्हसे अथ चैनम नित्य जातम नित्यम वामन्यसेमृतम तथाप्त्वं महाबाहो नैवं सोचितुमर्हसे जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्ममृतस्य च तस्माद् परिहर्यार्थेन त्वं सोचितुमर्हसे अव्यक्तादीन भूतानि व्यक्तिमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवनः आश्चर्यवत् पश्यति कश्चिदेन आश्चर्यवद् वदति तथैव चान्या आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहे नित्यमबद्धोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं सोचितुमर्हसे स्वधर्म चापेक्ष्य न विकम्पितुमर्हसि धर्म्यादि दुरुच्छ्रेयोऽन्यच्छत्रिश्च न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्मं संग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं चाहित्वा पापं वाप्स्यसि अकीर्तिं चापि भूतानि कथयन्तीत्येभ्याम् अम्भावितस्य च कीर्तिर्मरणादितिरिच्यते वयादृणः दुपरतं मश्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य वादाच्य बहुन वदस्यन्ति तवाहिता निन्दस्तव सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चया सुखे दुखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युजस्य नैवं पापं वाप्स्यसि एषा ते वियतः सांख्ये बुद्धयोगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्म बन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महितो भयात् व्यवसायात्मका बुद्धिरेके कुरुनन्दन बहुशाखायेनन्ताश्च बुद्ध्यो व्यवसायिनां यामिमां पुष्पतां वाचं प्रवदन्त्यविपश्चिता वेदवादरतः पार्थ नान्यास्ति तवादिन कामात्मना स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्ये गतिं प्रत भोगैश्वर्ये प्रसक्तानां तया पहचेषां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रिगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनार्थोदपाने सप्ता संलुप्तोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूरः माप्ते सङ्गस्तु कर्मणि योगस्था कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धासिद्धयोः समो भूत्वा समत्वं योगो उच्यते दूरेण हि अपरं कर्म बुद्धियोगात् धनञ्जय बुद्धयो सामन्विच्य कृपणा फलये तव बुद्धयुक्तो जहाति ह्यवभे सुकृत दुष्कृते तस्माद् योगाय युजस्य योगः कर्मसु कौशलं कर्मजं बुद्धयुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति नामयम् यदा ते मोहकलिलं बुद्धिर्वितरस्यते तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वाप्स्यसि अर्जुन उवाच स्थित प्रज्ञस्य का भाषा समाधिस्तस्य केशवः स्थिति किं प्रभासेत किमासीत ब्रजेत किम् श्रीभगवानुवाच प्रजहाते यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्नैवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु विघ्नमनः सुखेषु विगतेषु वीतरागभयक्रोधा स्थितिर्मुनिरुच्यते या सर्वत्रानविस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टे तस्या प्रज्ञा प्रतिष्ठता यदा सहस्ते चायं कूर्मो अङ्गानीव सर्वसा इन्द्रियाणीन्द्रियर्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठता विषया विनिवर्तन्ते निराहारस्य देहिनः
रसवर्जम रसोऽप्यस्य परम दृष्ट्वा निवर्तते यततो हि अपि कौन्तेय पुरुषस्य विपश्यताः इंद्रियाणि प्रमाथीनि हरन्ति पृषभं मनः तानि सर्वाणि संयमयुक्तयासीत मत्परा वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रदेशता ध्यायतो विषयान् पुंसः संगस्तेषु विजायते संगात् संजायते कामा कामात् क्रोधो विजायते क्रोधाद् भवति सम्मोहाय सम्मोहात् स्मृति विभ्रमा स्मृति विंसात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते राग द्वेष वियुक्तैस्तु विषयानिन्द्रियशरन् आत्मवशैर्य विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्न चेतसोऽय्यासु बुद्धि पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न च भावयता शांति शांतस्य कुतः सुखम् इंद्रियाणां हि चरतां येन मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाभमिवां वशे तस्मादस्य महाबाहो निगृहीतानि सर्वसा इंद्रियाणि इंद्रियर्थेभ्यस्य तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनिः आपूर्यमाणमचल प्रतिष्ठं समुद्रमापा प्रविशन्ति तद्वत् कामायं प्रविशन्ति सर्वे सशान्तिम् आप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निष्प्रः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वास्यामन्तकाले यत् ब्रह्मनिर्वाणं गच्छति। ओम तस्य श्रीमद्भगवद्गीतासु उपनिषद ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसे चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत किम कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्तेन श्रियोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्माणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठति कर्मकृते कार्यते यवसा कर्म सर्वा प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्यास्ते मनसा स्मरन् इंद्रियार्थानि विमूढात्मा मिथ्याचारः स उच्यते। यस्तु इंद्रियाणि मनसः नियम्यारभते अर्जुन कर्मेन्द्रिये कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मजायो हि कर्मणः शरीरयात्रापि च तेन प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्घः समाचर। स यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन पृष्ठभिस्सध्वमेषगोस्तिष्ठक कामदुःख देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्ता श्रेयः परमं वाप्स्यथ। इष्टान् भोगान् वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रत्ययभ्यो यो भुङ्क्तेस्तेनैव स यज्ञशिष्टासिना सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वघं पापा एव पच्यन्तात्मकारणात् अन्नादि भवन्ति भूतानि पर्जन्यादन्यसम्भवा अन्नादि भवन्ति भूतानि पर्जन्यादन्यसम्भवा यज्ञाद् भवति पर्जन्यो यज्ञा कर्मसमुद्भवा कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं
नानुवर्ते तेहया अघायुरिन्द्रियारामो मोघं च पार्थ जीवति यस्त्वात्मरतिरेव स्यादात्मतृप्तस्य मानवः आत्मन्नैव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रया तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो हि आचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धमाश्रिता जनकादया लोकसंग्रहमेवापि सम्पश्यन् कर्तुम् अर्हसि यदेदाचरितश्रेष्ठस्तत्तद्देव उत्तरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ते कर्तव्यं त्रिश्लोकेषु किञ्चन नानुवाप्तं वाप्तव्यं वर्तेव च कर्मणि यदि हम न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानं वर्तन्ते मनुष्या पार्थ सर्वशः उत्सेद्योरिमे लोकान् कुर्यां कर्म चेदहं शङ्करस्य कर्ता स्यामुपहन्यां विमा प्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तश्चिकीर्षुर्लोक संग्रहं न बुद्धिभेद जनयेद्ज्ञानां कर्मसंगिनां जोषेत सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तानि कृष्ण विदो मंदानि कृष्ण विचालयेत् मयि सर्वाणि कर्माणि सन्निषिध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युधस्य विगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते ते अपि कर्मभिः एतदभ्युसूयन्तो नानुतिष्ठन्ते मे मतं सर्वज्ञान विमूढस्तानि विद्य नष्टानि चेतसा सदृशं चेष्टते स्वस्याः प्रकृतिर्जानुवानपि प्रकृतिं यान्ति भूतानि निग्रहा किं करिष्यति इन्द्रियस्यार्थे रागद्वेषौ विवस्यतौ तयोर्न वशमागच्छेत् तौ हि यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मास्तु निष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छिन्ने बलादिविनियोजितः श्रीभगवानुवाच कामयेष क्रोधेष रजोगुणसमुद्भवा माचनो मा पापमा विद्धे न मयि वैरिणम् धूमेना व्रियते वह्निरेता दर्शो मलेन च यतोल्वेनावृत्तो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिर्रस्या इन्द्रियाणि मनोबुद्धिर्ष्याधिष्ठानमुच्यते एतैर्विमोहयतेष ज्ञानमाप्रत्यदेयनं तस्मात्त्वमिन्द्रियादौ नियमे भरतर्षभ पापमानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इंद्रियाणि पराण्यायुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु स एवं बुद्धेः परं बुद्ध्वा संस्थभ्यात्मन्मात्मना जैसत्वं महाबाहो कामरूपं दुरासुदम् ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। बोलिए सद्गुरु भगवान की जय।